कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते चतुर्थस्कन्धे अथ चतुर्विंशोऽध्यायः। मैत्रेय उवाच विजितास्वोदिराजासीत् पृथुपुत्र पृथुश्रवाः यवीयेभ्यो ददात् काष्ठा भ्रातृभ्यो भ्रातृवत्सलः हर्याक्षादिशत्प्राचीं धूम्रकेशाय दक्षिणां प्रतीचीम्ब्रकशङ्गाय तुर्यां द्रविणसे विभुः अन्तर्धानगतिं सक्रात् लब्ध्वान्तर्धानसंज्ञितः अपत्रयत्र माधत्तं शिखिण्डिन्यां सुसम्मतं पावकः पवमानश्च शुचिरित्यग्नयः पुरा वसिष्ठशापादुत्पन्ना पुनर्योगगतिं गता अन्तर्धानो नभस्वत्यां हविर्धानमविन्दत य इन्द्रमस्वहर्तारं विद्वानपि न जग्निवान् राज्ञां वृत्तिं करादानं दण्डशुक्लादिदारुणां मन्यमानो दीर्घशत्र व्याजेन विससर्जः तत्रापि हंसं पुरुषं परमात्मानमात्मदृक् यजंस्तल्लोकतामाप कुशलेन समाधिना हविर्धानाद् विदुरासूतसत्सुतान् वर्हिषदं गयं शुक्लं कृष्णं सत्यं जितव्रतं वर्हिषत्सु महाभागो हाविर्धानी प्रजापतिः क्रियाकाण्डेषु निष्णातो योगेषु च कुरुद्वः यस्येदं देवयजनं मनुयज्ञं वितन्वतः प्राचीनाग्रैकुशैरासीत् अस्त्रतं वसुधातलं सामुद्रीं देवदेवोक्ताम् उपयेमे शतद्रुतिं यां वीक्ष्य चारु सर्वाङ्गीं किशोरीं शुष्टलङ्कृतां परिक्रमतिमुद्वाहे चकमेऽग्निशुकीमिव विबुधासुरगन्धर्व मुनिसिद्धनरोरगाः विजिता सूर्यया दिक्षु क्वणयन्त्यैव नूपुरै प्राचीनवर्हिषपुत्रा शतधृत्यां दशाभवन् तुल्यनामव्रता सर्वे धर्मस्नाता प्रचेतसः पित्रा दृष्टा प्रजा सर्गे तपसेर्नमवाविशन् दशवर्षसहस्राणि तपसार्च्यस्तपस्पतिं यदुक्तं पतिदृष्टेन गिरिशेन प्रसीदता तद्ध्यायन्तो जपन्तश्च पूजयन्तश्च संयता विदुर उवाच प्रचेतसां गिरित्रेण यथासीत् पथि सङ्गमः यदुताह हरप्रीत तन्नो ब्रह्मन् वदार्थवत् सङ्गम खलु विप्रशे शिवेनेह शरीरिणां दुर्लभो मुनयो दध्युरसङ्गाद्यमभीप्सितम् आत्मा रामोऽपि यस्त्वस्य लोककल्पस्य राधसे शक्त्या युक्तो विचरति घोरया भगवान् भवः मैत्रेय उवाच प्रचेतस पितुर्वाक्यं शिरसादाय साधव दिशं प्रतीचिं प्रययुस्तपस्यादृतचेतसः समुद्रम् उपविस्तीर्णम् अपश्यन् सुमहत्सरः महन्मन इव स्वच्छं प्रसन्नसलिलाशयं नीलरक्तोत्पलाम्बोज कल्वारेन्दीवराकरं हंससारसचक्राव कारण्डवनिकूजितं मत्तभ्रमरसौश्वर्य हष्टरोमलताङ्ग्रिपं पद्मकोसरजो दिक्षु विक्षिप्रत्पवनोत्सवम् तत्र गान्धर्वमाकर्ण्य दिव्यमार्गमनोहरं विशिस्मयुराजपुत्रास्ते मृदङ्गपणवाद्यनु तर्ह्येव सरसस्तस्मान् निष्क्रामन्तं सहानुगम्
उपगीयमानम् अमर प्रवरं दिवुदानुगै तप्तहेमनिकायाभं सितिकण्ठं त्रिलोचनं प्रसादसुमुखं वीक्ष्य प्रणेमुर्जातकौतुका स तान् प्रपन्नार्तिहरो भगवान् धर्मवत्सलः धर्मज्ञानशीलसम्पन्नान् प्रीतः प्रीतानुवाचः। श्रीरुद्र उवाच यूयं वेदिषदपुत्रा विदितं वच्चकीर्षितम् अनुग्रहाय भद्रं व एवं मे दर्शनं कृतं य परं रंहसो साक्षात् त्रिगुणाजीवसंज्ञितात् भगवन्तं वासुदेवं प्रपन्नः स प्रियो हि मे स्वधर्मनिष्ठः शतजन्मभिपुमान् विरिञ्चितामेति ततः परं हि माम् अव्याकृतं भागवतोऽथ वैष्णवं पदं यथाहं विबुधा कलात्यये अथ भागवता यूयं प्रियास्थ भगवान् यथा न मद्भागवतानां च प्रेयान्योऽस्ति कर्हिचित् इदं विविक्तं जप्तव्यं पवित्रं मङ्गलं परं निःश्रेयसकरं चापि श्रूयतां तद्वदामि वः। मैत्रेय उवाच इत्यनुक्रोशहृदयो भगवानाहता शिवः बद्धाञ्जलिन् राजपुत्रान् नारायणपरो वचः। श्रीरुद्र उवाच जितं च आत्मविद्धुर्य स्वस्तये स्वस्तिरस्तु मे भवताराधसाराद्धं सर्वस्मा आत्मने नमः। नमो पंकजनाभाय भूतसूक्ष्मेन्द्रियात्मने वासुदेवाय शान्ताय कूटस्थाय स्वरोचिषे संकर्षणाय सूक्ष्माय दुरन्तायान्तकाय च नमो विश्वप्रबोधाय प्रद्युम्नायान्तरात्मने नमो नमो निरुद्धाय ऋषिकेशेन्द्रियात्मने नमः परमहंसाय पूर्णाय निभृतात्मने स्वर्गापवर्गद्वाराय नित्यं शुचिषदे नमः। नमो हिरण्यवीर्याय चातुर्होत्राय तन्तवे नमः ऊर्ज इषे त्रय्या पतये यज्ञरेतसे तृप्तिदाय च जीवानां नमः सर्वरसात्मने सर्वसत्त्वात्मदेहाय विशेषाय स्थवीयसे नमस्त्रैलोक्यपालाय सह ओजो बलाय च अर्थलिङ्गाय नवसे नमोऽन्तर्बर्हिरात्मने नमः पुण्याय लोकाय अमुस्मै भूरिवर्चसे प्रवत्ताय निवृत्ताय पितृदेवाय कर्मणे नमो धर्मविपाकाय मृत्यवे दुःखदाय च नमस्त आशिषामीश मनवे कारणात्मने नमो धर्माय वृहते कृष्णाय कुण्ठमेधसे पुरुषाय पुराणाय सांख्ययोगेश्वराय च शक्तित्रयसमेताय मीडुषेऽहङ्कृतात्मने चेत आकूतिरूपाय नमो वाचो विभूतये दर्शनं नो दिदिक्षूणां देहि भागवतार्चितं रूपं प्रियतमं स्वानां सर्वेन्द्रियगुणाञ्जनं स्निग्धप्राविड्घनश्यामं सर्वसौन्दर्यसङ्ग्रहं चार्वायुतचतुर्बाहुं सुजातरुचिराननं पद्मकोशपलाशाक्षं सुन्दरभ्रूषुनासिकं सोद्विजं सुकपोलास्यं समकर्णविभूषणं प्रीतिप्रहिषतापाङ्गम् अलकैरूपशोभितं लसत्पङ्कजकिञ्जल्कदुकूलं मृष्टकुण्डलं स्फुरत्किरीटवलय हारनूपुरमेखलं शङ्खचक्रगदापद्ममालामण्युत्तमर्धिमत् सिंहस्कन्धस्त्विषो बिभ्रत् सौभगग्रीवकौस्तुभं श्रियान् पायिन्यया क्षिप्त निकषास्मोरसोल्लसत् पूररेचकसंविघ्न वलिवल्गुदलोदरं प्रतिसङ्क्रामयद्विश्वं नाभ्यावर्तगभीरया श्यामशोण्यधिरोचिष्णुर्दुकूलस्वर्णमेखलं समचावृङ्गृजङ्घोरु निम्नजानुषुदर्शनं
पदासरत्पद्मपलासरोचिषा नखद्युविर्णोऽन्तरघं विधुन्वता प्रदर्शय स्वीयमपास्तसाद्वशं पदं गुरोमार्गगुरोस्तमोजुषाम् एतद्रूपमनुध्येयम् आत्मशुद्धिम् अभीप्सतां यद्भक्तियोगो भयद स्वधर्ममनुतिष्ठतां भवान् भक्तिमतालभ्यो दुर्लभः सर्वदेहिनां स्वाराज्यस्याप्यभिमत एकान्तेनात्मविद्गतिः तं दुराराध्यमाराध्य सतामपि दुरापया एकान्तभक्त्या को वाञ्छेत् पादमूलं विना वहि यत्र निविष्टमरणं कृतान्तो नाभिमन्यते विश्वं विद्वशयन् वीर्य शौर्यविस्फूर्जितभ्रुवा क्षणार्धेनापि तुलये न स्वर्गं न पुनर्भवं भगवत्सङ्गिसङ्गस्य मृत्यानां किमुताशिषः अथानघाङ्ग्रेस्तव कीर्तितीर्थयोर् अन्तर्वहिष्णानविधूतपाप्मनां भूतेष्वनुक्रोशसु सत्त्वशीलिनां स्यात्सङ्गमोऽनुग्रह एषनस्तव न यस्य चित्तं बहिरर्थविभ्रमं तमो गुहायां च विशुद्धमाविशत् यद्भक्तियोगानुगृहीतमञ्जसा मुनिर्विचिष्टे ननु तत्र ते गतिम् यत्रेदं व्यजते विश्वं विश्वस्मिन्नवभाति यत् तत्त्वं ब्रह्म परं ज्योतिराकाशमिव विस्तृतं यो माययेदं पुररूपया सजत् विवर्तिभूय क्षपयत्यविक्रियः यद्भेदबुद्धिः सदैवात्मदुःस्थया तमात्मतन्त्रं भगवन् प्रतीमहि क्रियाकलापैरिदमेव योगिनः श्रद्धान्विता साधु यजन्ति सिद्धये भूतेन्द्रियान्तःकरणोपलक्षितं वेदे च तन्त्रे च त एव कोविदा त्वमेक आद्य पुरुष सुप्तशक्ति तया रजसत्त्वतमो विविद्यते महानहं खं मरुदग्निवार्धरा सौरर्षयो भूतगणा इदं यतः षष्ठं स्वशक्तेदमनो प्रविष्ट चतुर्विधं पुरमात्मंशकेन अथो विदुस्तं पुरुषं सन्तमन्तर्भुङ्क्ते हृषीकैर्मधुसारगम्य स एष लोकानतिचण्डवेगो विकर्षसि त्वं खलु कालयानः भूतानि भूतैरनुमेयतत्त्वो घनावलिर्वायुर्वा विषय्य प्रमत्तमुच्चैरिति कृत्य चिन्तया प्रबद्धलोभं विषयेषु लालसं त्वमप्रमत्तः सहसा विपद्यसे क्षुल्लेलिहानो हिरिवाखुमन्तकः कस्त्वत्पदाब्जं विजहाति पण्डितो यस्तेव मानव्ययमानकेतनः विशङ्कयास्मद्गुरुरर्चति स्म यद् विनोपपत्तिं मनवश्चतुर्दश अथ त्वमसि नो ब्रह्मन् परमात्मन् विपश्चितां विश्वं रुद्रभयध्वस्तम् अकुतश्चिद्भया गतिः इदं जपत भद्रं वो विशुद्धानपनन्दना स्वधर्ममनुतिष्ठन्तो भगवत्यर्पिताशया तमेवात्मानमात्मस्थं सर्वभूतेष्वस्थितं पूजयध्वं गणन्तश्च ध्यायन्तश्चाकृषद्धरिं योगादेशमुपासाद्य धारयन्तो मुनिव्रता समाहितधिय सर्व एतदव्यसतादृता इदमाह पुरास्माकं भगवान् विश्वशक्पति भृग्वादीनाम् आत्मजानां शिशिक्षु संशिक्षतां ते वयं नोदिता सर्वे प्रजासर्गे प्रजेश्वरा अनेन ध्वस्ततमश शिशिक्ष्मो विविधा प्रजा अथेदं नित्यदा युक्तो जपन्नवहितपुमान् अचिराश्रेयमाप्नोति वासुदेवपरायणः
श्रेयसामिह सर्वेषां ज्ञानं निःश्रेयसं परं सुखं तरति दुष्पारं ज्ञाननौर्ण्यव्यसनार्णवं य इमं श्रद्धया युक्तो मद्गीतं भगवस्तवम् अधीयानो दुराराध्यं हरिमाराध्ययत्यशौ विन्दते पुरुषो मुष्मात् यदिच्छत्य सत्वरं मद्गीतगीता सुप्रीता श्रेयसामेकवल्लभात् इदं यकल्य उत्थाय प्राञ्जलिश्रद्धयान्वित शृणुयात् श्रावयेन्मृत्यो मुच्यते कर्मबन्धने गीतं मयेदं नरदेवनन्दना परस्य पुंस परमात्मनस्तवम् जपन्त एकाग्रधियस्तपो महत् चरध्वमन्ते तत आप्स्यतेप्सितम्। जय जय स्वस्ति। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थे स्कन्धे रुद्रगीतं नाम चतुर्विंशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।